द्विपदाय चतुष्पदाः विषन्दाय शतचन्द संयन्तु वाता सोमाः सह छन्दसाविदः सह प्रमारिकयः सुतदैव्याः पूर्वे काम्पन्धामनुशरीरान्वादेभिरेर्यो जजागतो दूरमुदैति दैवं तदुस्तस्य तथैवैति दूरङ्गमं ज्योतिकां ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमतो देह कर्माण्यपदो मणिकिनो यजे कृण्वन्ति विदधे बुधीराः यदपूर्वं जगमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमतो यज्ञानमुदचेतो ज्योतिरन्तरमृतं प्रजातो यस्मान्नरिते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमतो देनेदं भूतं भुवनं परिगृहीतममृतेन सर्वं मायेन यज्ञस्तायते सप्तहोता तन्मे मनः शिवसङ्कल्पमतो यस्मिन्नरितः सामयजो मुखे यस्मिन् प्रतिष्ठिता रतनभाविवारा यस्मिन् शिवं सर्वमोदं प्रजानां तन्मे मनः शिवसङ्कल्पमतो सुभारती स्वानि वयन्मनुज्ञाने देवीषु विवादिनैवापतिषन्नरचिरञ्जविषं तन्मे मनः शिवसङ्कल्पमतो हरिः ओं सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपादः स भूमिगुं सर्वस्मिन्वाजतिष्ठदशाङ्गुलं मा गुरुहरे वेदगुं सर्वं निबोधं यजवाम्यं मा हुदामिषेजानो जदन्नेनाधिरोहति एतावानस्य महिमातो जायाच पूर्वः पादो स विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्भवै पूर्वः पादो सेहा भवत्पुनः ततो विमं विरामशासनानशने अवेदतो विराड जायत विराजो अधिपूर्वः स जातो अत्यरिचतपसात् भूमिमतो पुरः तस्मादेन सर्वभूतः संविदं विगतायं मा पशुस्ताञ्जले वायव्यानारण्या ग्राम्याश्च तस्मादेन सर्वभूतरितः सामानि जनिरे छन्दागुजिनिरे तस्मादयुतस्मादयायत तस्मादश्वायायन्तजेके भयादतः गावो हरिरे तस्मादस्माजाता हयावयः तं जरं वरैवं पुरुषं जातमकृता तेन देवा अयजन्तदाध्यारिकयसये पुरुषं रजतोः कथिता जगद्वयन्नामुखं किमस्यासीत् किं बाहो किमोरोपादा ब्राह्मणो समुखमासीत् बाहुरायण्यः कृतः ऊरो तदसयेषः प्रजाकोशो अजायत चन्द्रमा मनसो जातचक्षोः सूर्यो अजायत श्रोत्राद्वायुशप्राणश मुखादग्निरजायत नाभ्यायासीदन्तरिक्षगुं शेष्णो द्यौः समवतत पद्भ्यां भूमिदिशः श्रोत्रा तथा लोकान् पुरुषेण देवाय यमदन्वद वसन्तो स्यासीदायं ग्रीष्महिमाचरसभिः तथा तन्वरितस्ते सतसमितः पिताः देवाय जगन्माना अवदनन् पुरुषं रजं माजनेन यज्ञमयन्त देवासानि धर्माणि प्रधर्माण्यासन्न देहनागं महिमानः स्वयं तैत्र पूर्वे साध्याः सन्ति देवाः संविदः पृथिवीरसाश विश्वकर्मणः समवर्तदाग्रे तदुषाविदरूपमेति तन्मतस देवत्वमायाणमते वेदाहमेतं पुरुषं महन्तमादित्यवर्णं तमसः परस्तात् तमेव विद्वाति मृत्युमेति नान्यः पन्था विद्यते जनाय प्रजापति चरति गर्भे अन्तर्जायमानो बहुधा विजायते तस्य योनिं परिपश्यन्ति देवास्मिन् अससूवनानि विश्वायो देवेभ्यः देवानां पुरोहितः पूर्वो यो देवेभ्यो जातो नमो रुचाय ब्रह्मणे रुचं ब्रह्मं जनयन्तो देवा वेदपुरुषं। कुर्वन्नायथैवं ब्राह्मणो विद्यस्य देवासन्वशेषीषते लक्ष्मीजवज्ञावहोरात्रे निरूपमिनो व्यातं महिगाण सर्वलोकं महिगाण हरिः ओम आशोषितानो विभवो न भीमो गणागणः चोवणचरिगणीनाम सङ्क्रन्दनो निमिक एकवीरः शतपुंसेनायत्वाकमीन्द्रः सङ्क्रन्दनेन निमिकेन विष्णुनायुतारेण श्रवणेन विष्णुनाथेन्द्रेण युधो नरैकोस्तेन विष्णासैकोस्ते सणिकङ्गिर्वसे सगुंसिष्टं सयुध इन्द्रो गणेन सगुंसिष्टं सोमपावाशतयुग्रदन्वा प्रतीता विरस्ता बृहस्पते परिधीयारतेन क्षोभामितामववाधमानः प्रवञ्जन्सेनाः प्रवृणो युधाजयनस्माकमेन्द्रपितारथानामाफलविजाय सवीराः प्रवीराः सहस्वाङ्गाजी समानव्राभिवीरो अभिस्वासहो जायैतमिन्द्रतमाजितकोविद गोत्रविदं गोविदं वज्रवाहुं जयन्तमजमृण्णमोजसा इमपुंसजाता अनुवीरैतमिन्द्रपुंसकायो अनुसपुंसवत्वम् अभिगोत्राणि सहसा गाहमानो दयो वीरः शतमन्युरिन्द्रः सुशवणः पृतनाकारयोऽस्माकपुंसेना अवधुतैषो इन्द्र आसनेता बृहस्पतिर्दक्षिणायज्ञः पुरहेतु सोमः देवसेना नाम विभञ्जतीनाञ्जयन्तीना मरुतो यन्तो ब्रह्म इन्द्रसविनो वरुणस्य राजा आदित्यानां मरुतः कुमरसः ब्रह्म महामनसा भुवनत्यवाणां लोको देवानां जयतामुतस्तात्र उत्तरिखयमगवण्णायुधानुत्वानां जयतायन्तु गोपाः अस्माकमिन्द्रः स्मृते कुत्वजे अस्माकं चारिकवस्था जयन्तु अस्माकं वीरा उत्तरे भवन्तस्माकु देवा अवताह वेगो अमेकाङ्गितं प्रतिलो वयन्ति गृहाणाकाम्यपरेपरेहि अभिप्रेहि विदर्शो रन्देनामित्रा समसा सचन्दामा अवसिता परापदरसते ब्रह्म सकुञ्चिते गच्छामित्रा प्रपद्यसवानि काञ्चनो शिवः प्रेता जयता नर इन्द्रो वः शर्मयचतो गावः सन्तु बाहवो नान्विजायता सदा असौ यासेना मरुतः परे कामभेदिन ओजसा स्मृतमाणा ताङ्गो हततमसा प्रतेन यदामि अन्यो अन्यन्नयानन्न यत्रवाणाः संवदन्ति कुमारा विजिका इव तन्न इन्द्रो बृहस्पतिरविजिः शर्म यच्छतो विश्वाः शर्म यच्छतो मर्माणि ते वर्मणा जातयामि सोमस्वाराजामि तेनानुपसामा उरोध्वरीयो वरुणसे कृणोतु ययन्तत्वानु देवानन्दो हरिः ओं मामि प्राणप्रकिणोतु सोम्यं मध्वायुधज्ञपदामभिमुतं मा पादयोतो यो अभिरक्षतिस्मरा प्रजाः उपो विरायति उदयञ्जातवेदसं देवं सूर्यं माजेन पावकचक्षसा पुरण्यन्तञ्जना अनोदं वरुणोदसी देव्यावद्वयो आगतगुं रथेन सूर्यत्वजामध्वायिगमं समञ्चादे तं प्रणदायं वेदचितं देवानां तं प्रणदा पूर्वता विश्वदेवता ज्येष्ठतादिं कुर्विदं प्रतीचीनं विजरन्दोऽसे धुनिमाशं जयन्तमनुजा सुवदते अयं वेण चोदयति विमाने हिमममागुसङ्गमे सूर्यसचिन्नमिकामदिवीर्यहन्तीति देवानामुदकादनीकञ्चक्षुतस्याग्नेयाभ्याजावापृथवी अन्तरिक्षगुं सूर्य आत्मा जगतस्य सुखस्य विविदते सुदति विश्वानरः सविता देव एतो अभियथा युवानो वसतानो विश्वं जगदविपिरे मणिकाय ददगजहन्नुदगाभिसूर्या स्रवन्तमिन्द्रदेवजे धरणेषु दशतो सूर्या विश्वमावासिरोचनं मातसूर्यस्य देवत्वं तन्महि त्वं मध्यागतो विदतगुं। सञ्जवार यदेदयुक्तायितास्तादान्द्रात्रिवासस्तमवेस्मै तन्मृतस्य वरुणस्याभिचक्षे सूर्यो रूपान् विणुते गौरूपसे अनन्तमन्यदुसमाजः कृष्णमन्यदलितः संवरन्ति ब्रह्मः सूर्यपरादित्यमः हरिमहसे ततो महिमा पणस्यते तादेव महासि देव महासि मन्ना देवानां वसुरः पुरोहितो विभ्योतिरायन्दैव सूर्य विप्रयन्द्रसभ्यत वसूनि जाते जनमानवो यथा प्रतिभागन्नदेति वा जाते उदिता सूर्यसनिरगुं तन्नो मित्रो वरुणो मामहन्तमदितिः सिन्धो पृथिवी उदद्योः आग्नेन रजसा वर्तमानो निवेदयन्नमृतं प्रजञ्जा हिरण्ययेन दवितारतेन देवो याति भुवनानि पश्यन् हरिः ॐ नमस्ते रुद्रमन्यमोदोदैकवे नमः बाहुभ्यां नमः जाते रुद्रदिवादनो पापकाशने तया न संवासन्तमया देशन्ताविजागजे यामि गिरिछन्दास्ते विभवसवे शिवाङ्गिरिता कुरु माहि पुंसेः पुरुषं जगदा शिवेन वचसा गिरिशा च वदामसि यदा नः सर्वमियरजतमं सुमना असदा व्यवोचदधिवक्ता प्रथमो देव्यो विगत ऐकसवाञ्चं वयं प्रवासयातु नो धराजेः परासुवा असौ यसाम्रो अरुणो बभ्रोः सुमङ्गलाजेन गोर्गावितो सहस्रशोपेवागुणीमहे असौ यो वसवदिनीलग्रीवो विलोहितः उदैनं गोपादिजन्नर्यन्नुदार्यासदितो मृडयादिनः नमो सुवीरदेवाय दाताय मेरुवे अतो जेतुमानो अन्तेभ्यो नमः पञ्चदन्प्रणतपुरोराज्ञुर्यामाया च ते असैकवः पराचा भगवो वपाभियन्तनो कवचिनो विदल्यो बाणपाकुसरणि जन्मदजायिकवः पुरुषनिकं गते जाते त्रिमेषु समासे बभूवते धनोः तया स्वां परिपूजा परिते जन्मनो हेतिरस्माभिणतु विश्वतः दोदयपुरिसवारे सहस्राग्रहे नः सुमना भवानमसरायुधायानाददाय स्मरे उवाभ्यामुदते नमो बाहुभ्यामपदन्वणे मानो मान्नमुदमानो मानव्यन्तमुदमानव्यं मानो वदेः पितरं मोदमातरं मानः प्रियासन्भोर्धरे मानतो वेदनये मानवाय विमानो भोगुमानो द्वे पुरीरिवः मानो वीरान्द्रवादिनो वदीय विमन्तः तदमित्वा हवामहे नमो हिरण्यवाहवे सेनानेरिरञ्चपतये नमो नमो वृषेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः पिञ्जराय पदे पदीनां पतये नमो नमो हरिकेशायो भवेदिने पुत्राणां पतये नमो नमो भुजाय व्याधिने नानां पतये नमो नमो भवसये तेजगतां पतये नमो नमो रुद्राय ददाये नेत्राणां पतये नमो नमः सूताय अन्देवनानां पतये नमो नमो रोहिताय समदये मित्राणां पतये नमो नमो भुवन्मये वायुपितायो गतीनां पतये नमो नमो मन्त्रिणे वाण्याय मित्राणां पतये नमो नमो चेर्भोगाय ग्रन्थय देवतीनां पतये नमो नमः कृष्णाय दया धावते सुतानां पतये नमो नमः रामाणाय निराधिनां व्याधिनीनां पतये नमो नमो निभङ्गिने कुलुमयसेनानां पतये नमो नमो निधेरवे परिचराय अरण्यानां पतये नमो नमो वञ्चते परिवञ्चते सायूनां पतये नमो नमो निगङ्गिराय पतये नमो नमो दिव्यो नन्दरभ्यो वृन्दानां पतये नमः नमः श्रीगिरिफलन्तानां पतये नमो नमो। नमः। तन्वानेभ्यः प्रतिदधाने वशवो नमो नमः। विशवो नमो नमो विसृतो विदशवो नमो नमः। स्वर्गो यागृशवो नमो नमः। शयानेभ्यः सीमे वशवो नमो नमः। शिरोधाविषवो नमो नमः। सभाभ्यः सभापतिर्षवो नमो नमो। श्रेभ्यो शपतिविषवो नमो नमः। विजयन्ति वशवो नमो नमो। गणाविषगुंहति विषवो नमो नमो। गणेभ्यो गणपति विषवो नमो नमो। भ्रातेभ्यो भ्रातपति विषवो नमो नमो। वृषेभ्यो वृषपति विषवो नमो नमो। विरूपेभ्यो विश्वरूपे विषवो नमो नमः। सेनाभ्यः सेनानि विषवो नमो नमो। रथेभ्यो हरते विषवो नमो नमः। क्षितिरासङ्गते विषवो नमो नमो। महद्भ्यो गर्भगे विषवो नमः। नमः सखेभ्यो रथकारे विषवो नमो नमः। पुरारेभ्यः कर्मारे विषवो नमो नमो। निखादेभ्यः पुञ्जिते विषवो नमो नमः। शनिभ्यो मृगज विषवो नमो नमः। शुभ्यः शुभति विषवो नमो नमो। भवाय च रुद्राय च नमः। शर्वाय च पशुपतये च नमो। नीलग्रीवाय च शितिकण्ठाय च नमः। कपलिने च कृतकेशाय च नमः। तदन्वने च नमो। गिरिशयाय च शिबिषाय च नमो। मेरुतमाय चेकुमते च नमो। स्वाय च वामनाय च नमो। बृहते च गृहीयते च नमो। वृधाय सवृते च नमो। व्याय च प्रथमाय च नमः। शवे चाजिराय च नमः। शीघ्राय च शीघ्राय च नमो। भूम्याय च वसन्याय च नमो। नादेयाय च दिव्याय च नमो। ज्येष्ठाय च कनिष्ठाय च नमः। पूर्वजाय च परजाय च नमो। मध्यमाय च बगल्वाय च नमो। जगन्याय च पतिनाय च नमः। सोभ्याय च प्रतिधराय च नमो। याम्याय च गेम्याय च नमः। योग्याय च प्रसन्याय च नमो। उर्याय च कर्याय च नमो। भन्याय च गताय च नमः। शवाय च प्रतिशवाय च नमः। शुकेनाय च सुरथाय च नमः। भवेदिने च नमो। बिल्बिने च कवचिने च नमो। वर्मिणे च वरुदिने च नमः। श्रुताय च सुसेनाय च नमो। गन्तव्याय च हरण्याय च नमो। जुनवे च पुरुषाय च नमो। निखङ्गिने चेकुदिमते च नमः। तीक्ष्णे कवे चायुधिने च नमः। स्वायुधाय च तन्मणे च नमः। नृत्याय च वध्याय च नमः। काट्याय च नीत्याय च नमः। गुल्याय च सरस्याय च नमो। नादेयाय च वैकन्धाय च नमः। गोप्याय च वट्याय च नमो। विज्ञाय च कार्याय च नमो। वेद्याय च नृत्याय च नमो। वर्ग्याय च वर्ग्याय च नमो। वाद्याय च रेक्म्याय च नमो। वास्तव्याय च वातुवाय च नमः। सोमाय च रुद्राय च नमः। साम्राय च अरुणाय च नमः। शङ्भवे च पशुपतये च नमो। उग्राय च भीमाय च नमो। घेवदाय च दूरेवदाय च नमो। हन्त्रे च हनीयसे च नमो। मृगेभ्यो हरिकेशेभ्यो नमस्ताराय नमः। शम्भवाय च मयोभवाय च नमः। शङ्कराय च महेश्वराय च नमः। शिवाय च शिवधराय च नमः। भार्याय च भार्याय च नमः। प्रसरणाय च शरणाय च नमः। शीर्षाय च कुल्याय च नमः। युगाय च वेजाय च नमः। शीर्षाय च प्रमदाय च नमः। विकुञ्चलाय च किरणाय च नमः। कपदिने च पुरते च नमः। हिरण्याय च प्रबुद्ध्याय च नमो। राज्याय च गोष्ठ्याय च नमः। सर्व्याय च गेयाय च नमः। हृद्याय च निवेद्याय च नमः। काव्याय च कवर्याय च नमः। हृद्याय च हृद्याय च नमः। बाहुभ्याय च रस्याय च नमो। लोभ्याय च लोभ्याय च नमो। उर्व्याय च सूर्याय च नमः। वर्णाय च पर्णजताय च नमो। गुरुमानाय।